अथ विष्णुः सभामध्ये तं सम्पूज्य गणेश्वरं तुष्टावपराय भक्त्या सर्वविघ्नविनाशकम् ईशित्वां स्तोतुमिच्छामि ब्रह्मज्योतिः सनातनम् नैव वर्णयितुं शक्तो स्म्यन्युरूपमनीहकम् प्रवरं सर्वदेवानां सिद्धिनां योगिनां गुरुं सर्वस्वरूपं सर्वेशं ज्ञानराशिस्वरूपिणम् अव्यक्तमक्षरं नित्यं सत्यमात्मस्वरूपिणं वायुतुल्यं च निर्लिप्तं चाक्षतं सर्वसाक्षिणम् संसारानवपारे च मायापोते सुदुर्लभे कर्णधारस्वरूपं च भक्तानुग्रहकारकं वरं वरेण्यं वरदं वरदानामपीश्वरं सिद्धं सिद्धिस्वरूपं च सिद्धिदं सिद्धिसाधनं ध्यानतिरक्तं ध्येयं च ध्यानासाध्यं च धार्मिकं धर्मस्वरूपं धर्मज्ञं धर्माधर्मफलप्रदम् बीजं संसारवृक्षाणामजिकुरं च तदाश्रयं स्त्रीपुंनपुंसकानां च रूपमेतदतीन्द्रियम् सर्वाद्यामग्रपूज्यं च सर्वपूज्यं गुणार्णवम् स्वेच्छया सगुणं ब्रह्म निर्गुणं स्वेच्छया पुनः स्वयं प्रकृतिरूपाञ्च प्राकृतं प्रकृतेः परं त्वां स्तोतुमक्षमोऽनन्तः सहस्रवदनैरपि न क्षमः पञ्चवक्त्रश्च न क्षमः चतुराननः सरस्वती न शक्ता च न शक्ताहं तव स्तुतौ न शक्ता च चतुर्वेदाः के वा ते वेदवादिनः इत्येवं स्तवनं कृत्वा मुनीशसुरसंसदि सुरे च सुरैः सार्धं विरराम रमापतिः इदं विष्णुकृतं स्तोत्रं गणेशस्य यः पठेत् सायं प्रातश्च मध्याह्ने भक्तियुक्तः समाहितः तद्विघ्ननाशं कुरुते विघ्नेश सततं मुने वर्धते सर्वकल्याणं कल्याणजनकः सदा यात्रे काले पठित्वा यो याति तद्भक्तिपूर्वकम् तस्य सर्वाभीष्टसिद्धिर्भवत्येव न संशयः तेन दृष्ट्वं च दुःस्वप्नं सुस्वप्नमुपजायते कदापि न भवेत् तस्य ग्रहपीडा च दारुणा भवेद्विनाशः शत्रूणां बन्धूनां चापि वर्धनम् शश्वदिघ्नविनाशश्च शस्यत् सम्यग् विवर्धनम् स्थिरा भवेत् गृहे लक्ष्मीः पुत्रपौत्रविवर्धनम् सर्वैश्वर्यमिह प्राप्य ह्यन्ते विष्णुपदं लभेत् फलं चापि च तीर्थानां यज्ञानां यद्भवेत् ध्रुवम्
महतां सर्वदानानां श्रीगणेशप्रसादतः। अथ विष्णुः सभामध्ये तं सम्पूज्य गणेश्वरं तुष्टावपराय भक्त्या सर्वविघ्नविनाशकम् ईशित्वां स्तोतुमिच्छामि ब्रह्मज्योतिः सनातनम् नैव वर्णयितुं शक्तो स्म्यन्युरूपमनीहकम् प्रवरं सर्वदेवानां सिद्धिनां योगिनां गुरुं सर्वस्वरूपं सर्वेशं ज्ञानराशिस्वरूपिणम् अव्यक्तमक्षरं नित्यं सत्यमात्मस्वरूपिणं वायुतुल्यं च निर्लिप्तं चाक्षतं सर्वसाक्षिणम् संसारानवपारे च मायापोते सुदुर्लभे कर्णधारस्वरूपं च भक्तानुग्रहकारकं वरं वरेण्यं वरदं वरदानामपीश्वरं सिद्धं सिद्धिस्वरूपं च सिद्धिदं सिद्धिसाधनं ध्यानतिरक्तं ध्येयं च ध्यानासाध्यं च धार्मिकं धर्मस्वरूपं धर्मज्ञं धर्माधर्मफलप्रदम् बीजं संसारवृक्षाणामजिकुरं च तदाश्रयं स्त्रीपुंनपुंसकानां च रूपमेतदतीन्द्रियम् सर्वाद्यामग्रपूज्यं च सर्वपूज्यं गुणार्णवम् स्वेच्छया सगुणं ब्रह्मा निर्गुणं स्वेच्छया पुनः स्वयं प्रकृतिरूपाञ्च प्राकृतं प्रकृतेः परं त्वां स्तोतुमक्षमोऽनन्तः सहस्रवदनैरपि न क्षमः पञ्चवक्त्रश्च न क्षमः चतुराननः सरस्वती न शक्ता च न शक्ताहं तव स्तुतौ न शक्ता च चतुर्वेदाः के वा ते वेदवादिनः इत्येवं स्तवनं कृत्वा मुनीशसुरसंसदि सुरेच्यः सुरैः सार्धं विरराम रमापतिः इदं विष्णुकृतं स्तोत्रं गणेशस्य यः पठेत् सायं प्रातश्च मध्याह्ने भक्तियुक्तः समाहितः तद्विघ्ननाशं कुरुते विघ्नेश सततं मुने वर्धते सर्वकल्याणं कल्याणजनकः सदा यात्रे काले पठित्वा यो याति तद्भक्तिपूर्वकम् तस्य सर्वाभीष्टसिद्धिर्भवत्येव न संशयः तेन दृष्ट्वं च दुःस्वप्नं सुस्वप्नमुपजायते कदापि न भवेत् तस्य ग्रहपीडा च दारुणा भवेद्विनाशः शत्रूणां बन्धूनां चापि वर्धनं शश्वदिघ्नविनाशश्च शस्यत् सम्यग् विवर्धनम् स्थिरा भवेत् गृहे लक्ष्मीः पुत्रपौत्रविवर्धनम्
सर्वैश्वर्यमिह प्राप्य ह्यन्ते विष्णुपदं लभेत् फलं चापि च तीर्थानां यज्ञानां यद्भवेत् ध्रुवं महतां सर्वदानानां श्रीगणेशप्रसादतः। अथ विष्णुः सभामध्ये तं सम्पूज्य गणेश्वरं तुष्टावपराय भक्त्या सर्वविघ्नविनाशकम् ईशित्वां स्तोतुमिच्छामि ब्रह्मज्योतिः सनातनम् नैव वर्णयितुं शक्तो स्म्यन्युरूपमनीहकम् प्रवरं सर्वदेवानां सिद्धिनां योगिनां गुरुं सर्वस्वरूपं सर्वेशं ज्ञानराशिस्वरूपिणम् अव्यक्तमक्षरं नित्यं सत्यमात्मस्वरूपिणं वायुतुल्यं च निर्लिप्तं चाक्षतं सर्वसाक्षिणम् संसारानवपारे च मायापोते सुदुर्लभे कर्णधारस्वरूपं च भक्तानुग्रहकारकं वरं वरेण्यं वरदं वरदानामपीश्वरं सिद्धं सिद्धिस्वरूपं च सिद्धिदं सिद्धिसाधनं ध्यानतिरक्तं ध्येयं च ध्यानासाध्यं च धार्मिकं धर्मस्वरूपं धर्मज्ञं धर्माधर्मफलप्रदम् बीजं संसारवृक्षाणामजिकुरं च तदाश्रयं स्त्रीपुंनपुंसकानां च रूपमेतदतीन्द्रियम् सर्वाद्यामग्रपूज्यं च सर्वपूज्यं गुणार्णवम् स्वेच्छया सगुणं ब्रह्म निर्गुणं स्वेच्छया पुनः स्वयं प्रकृतिरूपाञ्च प्राकृतं प्रकृतेः परं त्वां स्तोतुमक्षमोऽनन्तः सहस्रवदनैरपि न क्षमः पञ्चवक्त्रश्च न क्षमः चतुराननः सरस्वती न शक्ता च न शक्ताहं तव स्तुतौ न शक्ता च चतुर्वेदाः के वा ते वेदवादिनः इत्येवं स्तवनं कृत्वा मुनीशसुरसंसदि सुरे च सुरैः सार्धं विरराम रमापतिः इदं विष्णुकृतं स्तोत्रं गणेशस्य यः पठेत् सायं प्रातश्च मध्याह्ने भक्तियुक्तः समाहितः तद्विघ्ननाशं कुरुते विघ्नेश सततं मुने वर्धते सर्वकल्याणं कल्याणजनकः सदा यात्रे काले पठित्वा यो याति तद्भक्तिपूर्वकम् तस्य सर्वाभीष्टसिद्धिर्भवत्येव न संशयः तेन दृष्ट्वं च दुःस्वप्नं सुस्वप्नमुपजायते कदापि न भवेत् तस्य ग्रहपीडा च दारुणा भवेद्विनाशः शत्रूणां बन्धूनां चापि वर्धनम्
शश्वदिघ्नविनाशश्च शस्यत् सम्यग्विवर्धनम् स्थिरा भवेत् गृहे लक्ष्मीः पुत्रपौत्रविवर्धनम् सर्वैश्वर्यमिह प्राप्य ह्यन्ते विष्णुपदं लभेत् फलं चापि च तीर्थानां यज्ञानां यद्भवेत् ध्रुवम् महतां सर्वदानानां श्रीगणेशप्रसादतः। अथ विष्णुः सभामध्ये तं सम्पूज्य गणेश्वरं तुष्टावपराय भक्त्या सर्वविघ्नविनाशकम् ईशित्वां स्तोतुमिच्छामि ब्रह्मज्योतिः सनातनम् नैव वर्णयितुं शक्तो स्म्यन्युरूपमनीहकम् प्रवरं सर्वदेवानां सिद्धिनां योगिनां गुरुं सर्वस्वरूपं सर्वेशं ज्ञानराशिस्वरूपिणम् अव्यक्तमक्षरं नित्यं सत्यमात्मस्वरूपिणं वायुतुल्यं च निर्लिप्तं चाक्षतं सर्वसाक्षिणम् संसारानवपारे च मायापोते सुदुर्लभे कर्णधारस्वरूपं च भक्तानुग्रहकारकं वरं वरेण्यं वरदं वरदानामपीश्वरं सिद्धं सिद्धिस्वरूपं च सिद्धिदं सिद्धिसाधनं ध्यानतिरक्तं ध्येयं च ध्यानासाध्यं च धार्मिकं धर्मस्वरूपं धर्मज्ञं धर्माधर्मफलप्रदम् बीजं संसारवृक्षाणामजिकुरं च तदाश्रयम् स्त्रीपुंनपुंसकानां च रूपमेतदतीन्द्रियम् सर्वाद्यामग्रपूज्यं च सर्वपूज्यं गुणार्णवम् स्वेच्छया सगुणं ब्रह्म निर्गुणं स्वेच्छया पुनः स्वयं प्रकृतिरूपाञ्च प्राकृतं प्रकृतेः परं त्वां स्तोतुमक्षमोऽनन्तः सहस्रवदनैरपि न क्षमः पञ्चवक्त्रश्च न क्षमः चतुराननः सरस्वती न शक्ता च न शक्ताहं तव स्तुतौ न शक्ता च चतुर्वेदाः के वा ते वेदवादिनः इत्येवं स्तवनं कृत्वा मुनीशसुरसंसदि सुरे च सुरैः सार्धं विरराम रमापतिः इदं विष्णुकृतं स्तोत्रं गणेशस्य यः पठेत् सायं प्रातश्च मध्याह्ने भक्तियुक्तः समाहितः तद्विघ्ननाशं कुरुते विघ्नेश सततं मुने वर्धते सर्वकल्याणं कल्याणजनकः सदा यात्रे काले पठित्वा यो याति तद्भक्तिपूर्वकम् तस्य सर्वाभीष्टसिद्धिर्भवत्येव न संशयः तेन दृष्ट्वं च दुःस्वप्नं सुस्वप्नमुपजायते
कदापि न भवेत्तस्य ग्रहपीडा च दारुणा भवेद्विनाशः शत्रूणां बन्धूनां चापि वर्धनं शश्वदिघ्नविनाशश्च शस्यत् सम्यग् विवर्धनम् स्थिरा भवेत् गृहे लक्ष्मीः पुत्रपौत्रविवर्धनम् सर्वैश्वर्यमिह प्राप्य ह्यन्ते विष्णुपदं लभेत् फलं चापि च तीर्थानां यज्ञानां यद्भवेत् ध्रुवं महतां सर्वदानानां श्रीगणेशप्रसादतः इति श्रीब्रह्मवैवर्ते महापुराणे तृतीये गणपतिखण्डे श्रीविष्णुकृतं गणेशस्तोत्रं सम्पूर्णम्।